त एकदात मुनयः प्रातर्हुतहुताग्नयः सत्कृतं सोतमासेनं प्रपच्छुरिदमादरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावरविदो विदुः वेत्थ त्वं सौम्य तत्सर्वम् तत्त्वतस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितम् पुंसामेकान्ततः श्रेयः तन्नः शंसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दासु मन्दमतयो मन्दभाग्यायुपद्रुताः भूरीणि भूरि कर्माणि श्रोतव्यानि विभागशः अतः साधोऽत्र यत्सारम् समुद्धृत्य वनेशया ब्रूहि न श्रद्दधानानां येनात्मा सम्प्रसेदते सूत जानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानाम् अर्हस्यङ्गानुवर्णितुम् यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्न संस्कृतिं घोरां यन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यद्विभेति स्वयं भयम् यत्पादसंश्रयासूत मुनय प्रशमायनाः सद्यः पुनन्त्युपस्पृष्टाः स्वर्धुन्यापोऽनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेऽद्यकर्मणः शुद्धिकामो न शृणुयात् यशः कलिमलापहम् तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि न श्रद्दधानानां लीलया ददतः कलाः अथाख्या हि हरिर्धीमन् अवतारकथा शुभाः लीला विदधत स्वैरम् ईश्वरस्यात्ममायया वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे कृतवान् किल वेद्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढकपटमानुषः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसेनां दीर्घसत्रेण कथायां साक्षणा हरेः त्वं नः सन्दर्शितो धात्रा दुस्तरं निस्थितिर्षताम् कलिं सत्त्वहरं पुंसां कर्णधार इवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणे स्वां काष्ठामधुनोपेते धर्मः कं शरणं गतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। भगवत कथा और भगवत भक्ति का माहात्म्य। व्यास उवाच इति सम्प्रश्न संहृष्टो विप्राणमरौ महर्षणिः प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सूत उवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तर्वोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितीर्षतां तमोन्धम् संसारिणं करुणयाः पुराणगुह्यम् तम व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुनयः साधु पृष्टोऽहम् भवद्भिर्लोकमङ्गलम् यत्कृता कृष्ण सम्प्रश्नो येनात्मा सुप्रसेदते स वै पुंसां परो धर्मो यतो भक्तिरदोक्षजे। अहेतुक्य प्रतिहता ययात्मा सम्प्रसेदते वासुदेवे भगवते
भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यम् ज्ञानम् च यदहेतुकम् धर्मस्वनुष्ठितः पुंसाम् विश्वक्सेन कथासु यः नोत्पादयेद्यदि रतिम् श्रम एव हि केवलम् धर्मस्य ह्यापवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः कामस्य नेन्द्रिय प्रीतिः लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यश्चेह कर्मभिः वदन्ति तत्तत्त्वविदा तत्त्वम् यज्ञानमद्वयम् ब्रह्मेति परमात्मेति भगवानिति शब्द्यते तच्छ्रद्दधानाम् मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानम् भक्त्या श्रुतगृहेतया अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम् तस्मादेकेन मनसा भगवान् सात्वताम् पतिः श्रोतव्य कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा यदनुध्यासिना युक्ताः कर्मग्रन्थिनिबन्धनम् छिन्दन्ते को विदास्तस्य को न कुर्यात् कथारतिम् शुश्रूषो श्रद्दधानस्य वासुदेव कथारुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात् शृण्वताम् स्वकथाम् कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यवद्राणि विधुनोति सुहृत्सताम् नष्टप्रायेष्वभद्रेषु नित्यम् भागवत सेवया भगवत्युत्तमश्लोके भक्तिर्भवति नैष्ठिकी तदा रजस्तमो भावाः कामलोभादयश्च ये चेत एतैरनाविद्धम् स्थितम् सत्त्वे प्रसीदते एवम् प्रसन्न मनसो भगवद्भक्तियो गतः भगवत्तत्त्वविज्ञानम् मुक्तसङ्गस्य जायते भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे अतो वै कवयो नित्यम् भक्तिम् परमया मुदा वासुदेवे भगवते कुर्वन्त्यात्मप्रसादनेम् सत्त्वम् रजस्तम इति प्रकृतिर्गुणास्ते युक्तः परः पुरुष एक इहास्य धत्ते स्थित्यादये हरिविरिञ्चि हरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनुर्नृणाम् स्युः पार्थिवाद्दारुणो धूमः तस्मादग्निस्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वम् यद्ब्रह्मदर्शनम् भेजिरे मुनयोथाग्रे भगवन्तमधोक्षजम् सत्त्वम् विशुद्धम् क्षेमाय कल्पन्ते येनुतानिह मुमुक्षवो घोररूपान् हित्वा भूतपते नथ नारायणकलाशान्ता भजन्ति यनसूयवः रजस्तमप्रकृतयः समशीला भजन्ति वै पितृभूतप्रजेशादीन् श्रियैश्वर्यप्रजिप्सवः वासुदेवपरा वेदा वासुदेवपरा मखाः वासुदेवपरा योगा वासुदेवपराः क्रियाः वासुदेवपरम् ज्ञानम् वासुदेवपरम् तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः स एवेदम् ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासो गुणमय्या गुणौ विभुः तया विलसितेष्वेषु गुणेषु गुणवान्निव अन्तः प्रविष्ट आभाते विज्ञानेन वृजिम्भितः यथा व्यवहितो वह्निः दारुष्वेकः स्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावै भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुरतो देवतिर्यङ्नरादिषु इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषयोपाख्याने द्वितीयोऽध्यायः।